नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चंपू रामायणस्य तृतीय भागस्य प्रश्नोत्तरस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। श्रीरामः शिवधनुषः भङ्गं कस्यां नगर्याम् अकरोत्। मिथिला नगर्यां शिवधनुषः भङ्गं कृत्वा श्रीरामः कया सह विवाहम् अकरोत्। सीतया सह। श्रीरामस्य विवाहात् परं कस्य विवाहः अभूत्? लक्ष्मणस्य। लक्ष्मणस्य पत्न्याः नाम किम्? उर्मिला। उर्मिला कस्य पत्नी आसीत्? लक्ष्मणस्य। लक्ष्मणस्य विवाहात् परं कस्य विवाहः अभवत्? भरतस्य। भरतस्य पत्न्याः नाम किम्? माण्डवी। माण्डवी कस्य पत्नी आसीत्? भरतस्य। भरतस्य विवाहात् परं कस्य विवाहः अभवत्? शत्रुघ्नस्य। शत्रुघ्नस्य पत्न्याः नाम किम्? श्रुतकीर्तिः। श्रुतकीर्तिः कस्य पत्नी आसीत्? शत्रुघ्नस्य। कः चतुर्णां पुत्राणां चतस्रूणां पुत्रवध्वां विवाहम् अकारयत्? दशरथः। चतुर्णां पुत्राणां विवाहं कारयित्वा दशरथः कां नगरीं प्रत्यागच्छत्? अयोध्यानगरीं। दशरथः अयोध्यायां कं महर्षिम् अवलोकयत्? परशुरामम्। रुष्टः कः महर्षिः आसीत्? परशुरामः। कस्य अनुज्ञां प्राप्य दशरथः परशुरामस्य पूजार्चनादिकम् अकरोत्? विश्वामित्रस्य। कस्य पूजार्चनायां परशुरामः सन्तुष्टोऽभूत्? दशरथस्य। परशुरामः कया शान्तोऽभूत्? दशरथस्य अर्चनया। शान्तात् परं परशुरामः कम् उवाच? श्रीरामम्। कार्मुकशब्दस्यार्थः कः? धनुः। रुद्रोः इत्युक्ते किं? भुजः। अवजिगमिषुः कः? श्रीरामः। परशुरामस्य बाणं भङ्क्तुं कः अभिलषितवान्? श्रीरामः। परशुरामधनुः इति ज्ञात्वा कस्य नयनाभ्याम् अश्रूणि आगच्छत्? श्रीरामस्य। युद्धविरामं कः अनयत्? श्रीरामः। परशुरामं वीक्ष्य कस्य मनसि कृपाभावः आगतः? श्रीरामस्य। दशरथस्य राजधान्याः नाम किम्? अयोध्या। क्षेमशब्दस्यार्थः कः? कुशलम्। अयोध्यानगरी कस्य राजधानी भवति? दशरथस्य। तारुण्ययोगचतुरः कः? दशरथः। अतिवेलम् इत्युक्ते किम्? भृशम् अत्यधिकम् वा? इक्ष्वाकुनाथः कः? श्रीरामः। अत्र दशरथस्य ग्रहणं कर्तव्यम्। चतुरशिसेवे अत्र चत्वारः के? श्रीराम लक्ष्मण भरत शत्रुघ्नाः। पुत्रवधूभिः सह कः सौख्यम् अवाप्नोत्? दशरथः। कः देवेषु अत्याचारम् अकरोत्? रावणः। रावणः केषु अत्याचारम् कृतवान्? देवेषु। रावणस्य अत्याचारान् मुक्तिं प्राप्तुं देवा कस्य निकटम् अगच्छन्? नारायणस्य। नारायणः कुत्र निद्राम् अकरोत्? क्षीरसागरे। देवाः क्षीरसागरे कस्य स्तुतिम् अकुर्वन्? नारायणस्य। सार्ङ्गधनुर्धारी कः? भगवान् नारायणः। नारायणस्य धनुषः नाम किम्? सार्ङ्गधनुः। सार्ङ्गधनुः कस्य भवति? भगवत् श्रीकृष्णस्य। सर्वेषां जगज्जन्तूनां दुःखापहारकः कः?
भगवान् विष्णुः दुःखापहारकः कः नारायणाः दिव्य शरीरधारी कः भगवान् नारायणाः सर्वेषां संरक्षकः कः भगवान् नारायणाः नारायणाः केषां संरक्षकाः भवति मानव पशु मुनि ऋषि देवादीनां दयासागराः कः श्रीकृष्णाः कृष्णमेघश्यामाः कः भगवान् नारायणाः कृष्णमेघश्याम शरीरधारी कः भगवान् नारायणाः अद्य एतावत् पर्यन्तं तृतीय भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः चतुर्थ भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।